నారాయణీయం దశకం 33 వైవస్వతాఖ్యమనుపుత్ర నభాగజాత నాభాగనామక నరేంద్ర సుతోంబరీషः సప్తార్ణవావృతమహీదయతోऽపి రేమే त्वत्सङ्गिषु त्वयि च मग्नमना सदैव त्वत्प्रीतये सकलमेव वितन्वतोऽस्य भक्त्यैव देव न चराद वृथा प्रसादं येनास्य याचनमृतेऽप्यभिरक्षणार्थं चक्रं भवान् पविततारसहस्रधारं सद्वादशी व्रतमथो भवदर्चनार्थं वर्षं ददौ मधुवने यमुनोपकण्ठे पत्न्या समं सुमनसा महतीं वितन्वन् पूजान् द्विजेषु विसृजन् पशुषष्टिकोटिम् तत्रातपारणदिने भवदर्चनान्ते दुर्वासनास्य मुनिना भवनं प्रपेदे भोक्तुं वृतच्च स नृपेण परार्तिलो मन्दं जगाम यमुनां नियमान् विदास्यन् राज्ञादपारणमुहूर्तसमाप्तिखेदात् द्वारैव पारणमकारि भवत्परेण प्राप्तो मुनिस्तदथ दिव्यदृशा विजानन् विक्षिप्यन् क्रुद्धो द्रुतजटो विततानकृत्याम् कृत्याञ्च तामसि धरां भुवनं दहन्तीम् अग्रे विवीक्ष्य नृपतिर्न पदाचकम्पे त्वद्भक्तपादमभिवीक्ष्य सुदर्शनं ते कृत्यानलं शलभयन्मुनिमन्वधावीत् धावन्नशेषभुवनेषु बियास पश्यन् विश्वत्र चक्रमपि ते गतवान् विरिञ्चं कः कालचक्रमतिलङ्घयतीत्यपास्तः सर्वं ययौ स च भवन्तमवन्दतैव भूयो भवन्निलयमेत्य मुनिं नमन्तं प्रोचे भवानहमृषे ननु भक्तदासः ज्ञानं तपच्च विनयान्वितमेव मान्यं याह्यम्बरीशपदमेव भजेति भूमन् तावत् समेत्य मुनिना सह गृहीतपादो राजा वसृत्य भवदस्त्र मसावनौषीत् चक्रे गते मुनिरधादखिला शिष्योऽस्मै त्वद्भक्तिमागसि कृतेऽपि कृपाञ्च संसन् राजा प्रतीक्ष मुनिमेक